नमस्ते प्रिय प्रेक्षकाः। अत्र श्रीमदा वेदव्यासेन विरचितायाः भगवद्गीतायाः ज्ञानकर्मसन्न्यासयोगमिति चतुर्थ अध्यायात् समुद्धृतः 28तमः श्लोकः अहमत्र पठामि। द्रव्ययज्ञस्तपो यज्ञा योगायज्ञस्तथा परे स्वाध्यायज्ञानयज्ञाश्च यदयः संशितव्रताः। अतः श्लोकस्य पदच्छेदः द्रव्ययज्ञाः तपोयज्ञाः योगायज्ञाः तथा अपरे स्वाध्यायज्ञानयज्ञाः च यदयः संशितव्रताः। अनन्तरं श्लोकस्य अन्वयः तथा अपरे द्रव्ययज्ञाः तपोयज्ञाः योगायज्ञाः स्वाध्यायज्ञानयज्ञाः च यदयः संशितव्रताः। अन्ते श्लोकस्य सारांशश्च द्रव्यदानमिति यज्ञं कुर्वाणाः तपः इति यज्ञं कुर्वाणः तथा चित्तवृत्तिनिरोधम् इति यज्ञं कुर्वाणाः वेदाध्ययनरूपं यज्ञं शास्त्रज्ञानरूपं च यज्ञं कुर्वाणाः यदिवर्याः तीक्ष्णव्रतनिष्ठाश्च भवन्ति इति श्लोकस्य आशयः। धन्यवादः।